ॐ नमो नारायणाय। दशकं 69 रासक्रीडा। केशपाशधृतपिञ्चिकावितति सञ्चलन्मकरकुण्डलं हारजालवनमालिकाललितमङ्गरागगनसौरभम् पीतचेलधृतकाञ्चिकाञ्चितम् उदञ्चदंशुमणिनूपुरं रासकेलिपरिभूषितं तव हि रूपमीश कलयामहे। तावदेव कृतमण्डने कलित कञ्चुलीककुचमण्डले गण्डलोलमणिकुण्डले युवति मण्डलेऽथ परिमण्डले अन्तरासकलसुन्दरीयुगलम् इन्दिरारमणसञ्चरन् मञ्जुलां तदनुरासकेलिमयि कञ्चनाभसमुपाददाः। वासुदेव तव भासमानमिह रासकेलिरससौरभम् दूरतोऽपि खलु नारदागदितम् आकलय्य कुतुकाकुला। वेषभूषणविलासपेशल विलासिनी शतसमावृता नाकतो युगपदागता वियति वेगतोत्थसुरमण्डली। वेणुनादकृततानदानकलगानरागगतियोजनालोभनीय मृदु पादपातकृततालमेलनमनोहरं पाणिसङ्क्वणितकङ्कणञ्च मुहुरं सलम्बितकराम्बुजं श्रोणिबिम्बचलदम्बरं भजत रासकेलिरसडम्बरम्। श्रद्धया विरचितानुगानकृततारतारमधुरस्वरे नर्तनेथ ललिताङ्गहार लुलिताङ्गहार मणिभूषणे सम्मदेन कृतपुष्पवर्षमलम् उन्मिषद्दिविशदां चिन्मये त्वयि निलीयमानमिव सम्मुमोह सवधूकुलम्। स्विन्नसन्नतनु वल्लरी तदनु कापि नाम पशुपाङ्गना कान्तमं समवलम्बते स्म तव तान्तिभार मुकुलेक्षणा। काचिदाचलितकुन्तला नवपटीरसारगण सौरभं वञ्चनेन तव सञ्चुचुम्बभुजमञ्चितोरुपुलकाङ्कुरा। कापि गण्डभुवि सन्निधाय निजगण्डमाकुलितकुण्डलम् पुण्यपूरनिधिरन्ववाप तव पूगचर्वितरसामृतम्। इन्दिराविहृतिमन्दिरं भुवन सुन्दरं हि नटनान्तरे त्वामवाप्य ददुरङ्गना किमु न सम्मदोन्मददशान्तरम्। गानमीश विरतं क्रमेण किल वाद्यमेलनमुपारतम् ब्रह्मसम्मदरसाकुला सदसि केवलं न नृतुरङ्गनाः। नाविदन्नपि च नीविकां किमपि कुन्तलीमपि च कञ्चुलीं ज्योतिषामपि कदम्बकं दिवि विलम्बितं किमपरं ब्रुवे। मोदसीम्नि भुवनं विलाप्य विहृतिं समाप्य च ततो विभोः केलिसंहृदितनिर्मलाङ्गनव घर्मलेश सुभगात्मनां मन्मथासहन चेतसां पशुपयोषितां सुकृतचोदितः तावदा कलितमूर्तिरादधित मारवीरपरमोत्सवान्। केलिभेदपरिलोलिताभिरति लालिताभिरबलालिभिः। स्वैरमीश ननु सूरजापयसि चारुनाम विहृतिं व्यदाः। काननेऽपि च विसारशीतल किशोरमारुतमनोहरे सूनसौरभमये विलेसित विलासिनी शतविमोहनम्। कामिनीरिति हि यामिनीषु खलु कामनीयकनिधे भवान् पूर्णसम्मदरसार्णवं कमपि योगिगम्यमनुभावयन्। ब्रह्मशङ्करमुखानपीह पशुपाङ्गनासु बहुमानयन् भक्तलोकगमनीयरूप कमनीय कृष्ण परिपाहि मां। भक्तलोकगमनीयरूप कमनीय कृष्ण परिपाहि मां। भक्तलोकगमनीयरूप कमनीय कृष्ण परिपाहि मां। सर्वत्र गोविन्द नाम सङ्कीर्तनं। गोविन्द गोविन्द।